तमेव केवलं महतासि, तमेव सर्वं कल्पितं ब्रह्मासि, तं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्ममाम्, अवतारम्, अवश्रोतारम्, अवदातारम्, अवं च नमशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोत्तरात्तात्, अवचरात्तात्, सर्वमों तं आग्नेष्टं चिन्मे, त्वमानन्दमेष्टं ब्रह्मे, त्वं सच्चिदानन्दादियोऽसि, तं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वं जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्तस्तिष्ठति। कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ भद्रं कर्णे विश्वयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः, वशेम देवहितं यदायुः, स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्ताक्षिणो स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। अजगदीशा सर्वशीर्षं व्याख्यायामः। हरि ओं नमस्ते गणपते, तदेव प्रत्यक्षं।